तदेव देवी सदनं मध्यभागे विराजते सहस्रस्तम्भसंयुक्ता चत्वारस्तेषु मण्डपाः शृङ्गारमण्डपश्चैको मुक्तिमण्डप एव च ज्ञानमण्डपसंज्ञस्तु तृतीयः परिकीर्तितः एकान्तमण्डपश्चैव चतुर्थः परिकीर्तितः नानावितानसंयुक्ता नानाधूपैस्तु धूपिताः कोटिसूर्यसमाः कान्त्या भ्राजन्ते मण्डपाः शुभाः तन्मण्डपानां परितः काश्मीरवनिका स्मृता मल्लिका कुन्दवनिका यत्र पुष्पलताः स्थिताः असंख्याता मृगमदैः पूरिताः तत्स्रवान् नृपा महापद्माटवी तद्वद् रत्नसोपाननिर्मिता सुधारसेन सम्पूर्णा गुञ्जन्मत्तमधुव्रता हंसकारण्डवाकीर्णा गन्धपूरितदिक्तटा वनिकानां सुगन्धैस्तु मणिद्वीपं सुवासितं शृङ्गारमण्डपे देव्यो गायन्ति विविधैः स्वरैः सभासदो देवपरा मध्ये श्रीजगदम्बिका मुक्तिमण्डपमध्ये तु मोचयत्यनिशं शिवा ज्ञानोपदेशं कुरुते तृतीये नृपमण्डपे चतुर्थे मण्डपे चैव जगद्रक्षाविचिन्तनं मन्त्रिणी सहिता नित्यं करोति जगदम्बिका चिन्तामणिगृहे राजन् शक्तितत्त्वात्मकैः परैः सोपानैः दशभिर्युक्तो मञ्चकोऽपि अधिराजते ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः एते पञ्चकुराः प्रोक्ताः फलकस्तु सदाशिवः तस्योपरि महादेवो भुवनेशो विराजते या देवी निजलीलार्थं द्विधा भूत बभूवः सृष्ट्यादौ तु स एवायं तदर्धाङ्गो महेश्वरः कन्दर्पदर्पणासोऽद्यत् कोटिकन्दर्पसुन्दरः पञ्चवक्त्रः त्रिनेत्रश्च मणिभूषणभूषितः परसून्वरं च निजबाहुभिः दधानः षोडशाब्दोऽसौ देवः सर्वेश्वरो महान् कोटिसूर्यः प्रतीकाशः चन्द्रकोटिसुशीतलः शुद्धस्फटिकसङ्काशः त्रिनेत्रः शीतलद्युतिः वामाङ्के सन्निषण्णास्य देवी श्रीभुवनेश्वरी नवरत्नगणाकीर्णा
काञ्चीदामविराजिता तप्तकाञ्चनसन्नद्धा वैडूर्याङ्गदभूषणा कनच्छ्रीचक्रताटङ्का विटङ्कवदनाम्बुजा ललाटकान्तिविभव विजितार्थसुधाकरा बिम्बकान्तितिरस्कारी रदच्छदविराजिता लसत्कुङ्कुमकस्तूरी तिलकोद्भासितानना दिव्यचूडामणिस्फारा चञ्चन्द्रकसूर्यका उज्जत्कान्तिसमन्वच्छ समस्वच्छ नासाभरणभासुरा चिन्ताकालम्बितस्वच्छ मुक्तागुच्छविराजिता पाटीरपङ्ककर्पूर कुङ्कुमालङ्कृतस्तनी विचित्रविविधाकल्पा कम्बुसङ्कासकन्धर दाडिमी फलबीजाभा दन्तपङ्क्तिविराजिता अनर्घ्यरत्नघटिता मुकुटाञ्चितमस्तका मत्तालीमाला विलसद् अलकाढ्यमुखाम्बुजा कलङ्ककास्य निर्मुक्ता सरश्चन्द्रनिभानना जाह्नवी सलिलावर्ता शोभिनाभिविभूषिता माणिक्यशकलाबद्धा मुद्रिकाङ्गुलिभूषिता पुण्डरीकदलाकार नयनत्रयसुन्दरी कल्पिताश्च महाराग पद्मरागोज्ज्वलप्रभा रत्नकिङ्किणिकायुक्ता रत्नकङ्कणशोभिता मणिमुक्ता सरापार लसत्पदकसन्ततिः रत्नाङ्गुलिप्रवितता प्रभाजाललसत्करा कञ्चुकी गुम्फितापार नानारत्नततिर्ज्युतिः मल्लिकामोदधम्मिल्ला मल्लिका विसरावृता सुवृत्तनिबिडोत्तुङ्ग कुचभारालसा शिवा वरपाशाङ्कुशाभीति लसद्बाहुचतुष्टया सर्वशृङ्गारवेषाढ्या सुकुमाराङ्गवल्लरी सौन्दर्यधारा सर्वस्वा निर्व्याजकरुणामयी निजसंलापमाधुर्या विनिर्भर्सितकच्छपि कोटिकोटिरवीन्दूनां कान्तिं या बिभ्रति परा नानासखीभिः दासीभिः तथा देवाङ्गनादिभिः सर्वाभिः देवताभिस्तु समन्तात् परिवेष्टिता इच्छाशक्त्या ज्ञानशक्त्या क्रियाशक्त्या समन्विता इच्छाशक्त्या ज्ञानशक्त्या क्रियाशक्त्या समन्विता लज्जा तुष्टिः तथा पुष्टिः कीर्तिः कान्तिः क्षमादया लज्जा तुष्टिः तथा पुष्टिः कीर्तिः कान्तिः क्षमादया बुद्धिर्मेधा स्मृतिः लक्ष्मीः मूर्तिमत्योऽङ्गनाः स्मृताः जया च विजया चैवापि अजिता च अपराजिता
नित्या विलासिनी दोग्ध्री अघोरा अघोरा मङ्गला नवा पीठसेक्तय एतास्तु सेवन्ते यां पराम्बिकं यस्यास्तु पार्श्वभागेस्थो निधीतौ शङ्खपद्मकौ नवरत्नवहानद्यः तथा वै काञ्चनस्रवाः सप्तधातुवहानद्यो निधिभ्यां तु विनिर्गताः सुधासिन्ध्वन्तगामिन्यस्ताः सर्वा नृपसत्तमा सा देवी भुवनेशानी तद्वामाङ्के विराजते सर्वे त्वं महेशस्य यत्सङ्गादेव नान्यथा चिन्तामणिगृहस्यास्य प्रमाणं शृणु भूमिव सहस्रयोजनायामं महान्तः तत्प्रचक्षते तदुत्तरे महाशालाः पूर्वस्माद्विगुणाः स्मृताः अन्तरिक्षगतं त्वेतन् निराधारं विराजते संकोचच्च विकासच्च जायतेस्य निरन्तरं पटवत् कार्यवशतः प्रलये सज्जने तथा शालानां चैव सर्वेषां सर्वकान्तिपरावधि चिन्तामणिगृहं प्रोक्तं यत्र देवी महोमयी ये ये उपासकाः सन्ति प्रतिब्रह्माण्डवर्तिनः देवेषु नागलोकेषु मनुष्येष्वितरेषु च श्रीदेव्यास्ते च सर्वेऽपि व्रजन्त्यत्रैव भूमिप देवी क्षेत्रे योत्यजन्ति प्राणाः देव्यर्चने रताः ते सर्वे यान्ति तत्रैव यत्र देवी महोत्सवा घृतकुल्या दुग्धकुल्या दधिकुल्या मधुस्रवाः स्यन्दन्ति सरितः सर्वाः तथामृतवः पराः द्राक्षारसवः काश्चित् जम्बूरसवः पराः आम्रेक्षुरसवाहिन्यो नद्यस्तास्तु सहस्रशः मनोरथफलावृक्षा वाप्यः कूपास्तथैव च यथेष्टपानफलदान न्यूनं किञ्चिदस्ति न रोगफलितं वापि जरा वापि कदाचन न चिन्ता न च मात्सर्यं कामक्रोधादिकं तथा सर्वे युवानसस्त्रीकाः सहस्रादित्यवर्चसः भजन्ति सततं देवीं तत्र श्रीभुवनेश्वरीं केचित् सलोकतापन्नाः केचित् सामीप्यताङ्गताः सरूपतागताः केचित् साष्टीतां च परे गताः यास्तु देवतास्तत्र प्रतिब्रह्माण्डवर्तिनां समष्टयः स्थितास्तास्तु सेवन्ते जगदीश्वरीं सप्तकोटिमहामन्त्रा मूर्तिमन्त उपासते महाविद्याश्च सकलाः
साम्यावस्थात्मिकां शिवां कारणब्रह्मरूपां तां मायासबलविग्रहाम्।